कर्णस्य विद्वान् देवस्य एडो वयासिधिष्ठाः यजिष्ठो वहिनितमः शोषुषाणो विश्वाद्वेषांसि प्रमुख्य स्म स्वाहा इदमग्निवरुणाभ्यामिदम् नमः सत्वन्नो अग्निवमो भवति देधिष्ठोऽस्य अवशशो व्युष्टो अवयक्ष्वनो वरुणम् नराणो व्रीहिभृडीकम् सुहवो न येधि इदमग्निवरुणाभ्यामिदम् नमः इमम् मे वरुणाश्रुतेवमद्या च मृडया त्वामवस्युरातके स्वाहा इदम् वरुणायै धन् नमः तत्त्वाया मे ब्रह्मणा वन्दमान सदा शास्ते यजमानो हविर्भिः अहेणमानो वरुणे अभोदृशम् समान आयो प्रणोषि स्वाहा इदम् वरुणायै धन् नमः एते शतम् वरुणये सहस्रम् यज्ञिया अयास्याग्नेयस्य न विशस्ति पाच्य सत्यमित्वमयासि यानो यज्ञम् वास्य यानो देहि भेषजम् स्वाहा इदमग्ने अयसे इदम् नमः बुधोत्तमम् वरुणपाशमस्वधवादमम् विमध्यमम् श्रधाय अथा वयमादित्यभृते तवा नागशोभितये स्याम स्वाहा इदम् वरुणायादित्यायादितये च इदम् नमः समरसौ सचेतसा वरेपसौ मा यज्ञम् यच्छिष्टम् मा यज्ञपतिम् जात वेदसौ शिवौ भवतमद्य नः स्वाहा इदम् जात वेदोऽभ्यामिदम् नमः ओम् सूर्य ज्योति ज्योति सूर्य स्वाहा ओम् सूर्यो वर्च ज्योतिर्वर्च स्वाहा ओम् ज्योतिः सूर्य सूर्यो ज्योतिः स्वाहा सूर्यो वेतो स्वाहा